നമസ്തേ പ്രിയ പ്രേക്ഷകാः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्ये राज्यतलकर्षकविद्यार्थी पुरस्कारेण षष्ठकक्ष्या बालकः के.ए. आदित्यः इति 10 वयस्कः अलभत। आलपुഴ मण्डले चेर्तलपञ्चायत् षोडशे खण्डे श्री अजय सजिता दम्पत्योः एकपुत्रः सः केवलं कृषिद्वारा एव राज्यतलपुरस्कारसम्मानः 25,000 रूप्यकाणि सम्मानरूपेण सम्पादितवान्। बाल्यकालादारभ्य स्वपितृभ्यां साकं कार्षिकवृत्तौ व्यापृतः सन् अयं बालकः ततः परं स्वयमेव कार्षिकवृत्तिं समारभत। प्रभाते सायाह्ने च पठनात् परं कार्षिकपरिपालने सः दत्तश्रद्धः आसीत्। शाकैः साकं तण्डुलमत्स्यकृषयश्च तस्मै रोचते स्म। कृषिम् अभिभाव्य गृहे गो अज कुक्कुटशशकप्रभृतीनां परिपालने च सः वर्धिततत्परश्च भवति। आशंसाः। दक्षिण अमेरिका कोलम्बिया राष्ट्रे सोमवारे सञ्जाते भयङ्करे भूस्खलने 11,100 जनाः मृताः, 87 जनाश्च व्रणिताश्च अभवन्। स्खलितप्रासादमध्ये बहवः जनाः अवशिष्टाश्च सन्ति। तेषां रक्षप्रवर्तनानि च रक्षपुरुषसङ्घाः कुर्वन्ति। कोलम्बिया राष्ट्रस्य राजधान्याः बगोटे नगरात् 400 किलोमीटर् विदूरे ग्रामे एव भूस्खलनम् अजायत। रिक्टर् स्केल् इति भूकम्पमापिन्यां 7.4 तीव्रतायुक्तं भूस्खलनमेव रेखाङ्कितम् अस्ति। 2020 वर्षे सञ्जातभूस्खलने सहस्राधिकं जनाः मृताश्च अभवन्। धन्यवादः।